मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे हितं च मे वेद्यं च मे भूतं च मे भविष्यं च मे सुखं च मे प्रियं च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे खगश्च मे द्रविणं च मे यन्ता च मे कृतं च मे मृतं च मे अयक्ष्मं च मे रामयच्च मे जीवादुश्च मे दीर्घायुत्वं च मे अनवित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाय मे शक्तिश्च मे अर्थश्च एवश्च मे इतिश्च मे कृतिश्च मे अभिषिश्च इन्द्रश्च मे सोमश्च इन्द्रश्च मे सामश्च मे सोमश्च मे यजुश्च मे यज्ञो यज्ञेन कल्पताम् षट् मे चतुर्षष्ठ मे षष्ठौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे
ഒരു മിനിറ്റ്.